सर्वरोगशमणार्थस्तोत्रं भूतप्रेत अपि पिशाचाद्य यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेय यन्नामस्मरं दैत्यं पापं तापश्च नश्चति भीतिग्रहार्दिदुस्वप्न दत्तात्रेय न मामितम् ददृकस्फोटककुष्ठादि महामारिविषूचिका नश्यन्तन्येऽपि रोकाश्च दत्तात्रेय नमामितं सङ्गजादेशकालुत्था अपि साङ्क्रमिका गता शामन्तीयस्मरणतो दत्तात्रेय नमामितं सर्पवृश्चिकद्रष्टाणां शरी यन्नाम शरीणीनां यन्नामशान्तिदशीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विधिधराष्टिनाशनं यन्नामक्रूरमिघिनं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादिप्रयोगायस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेय नमामितं यश्चिश्च स्मरणात्स्त्यद्यो गतनष्टादि लभ्यते यः ईशः सर्वस्तत्राता दत्तात्रेय नमामितम् जयलाभयशः कामुर्धातु दत्तस्य यः स्तत्त्वं भोगमोक्षप्रदं सेम्यं पठेत् दत्त प्रियो भवेत् इति श्रीपरमपूज्य श्रीवासुदेवानन्दसरस्वतीविरचितं सर्वरोगश्रवणार्थस्तोत्रं सम्पूर्णं शुभं भवतु